मंत्र पुष्पम पेज 5 शांति मंत्र ओम श्री गुरुभ्यो नमः हरिः ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ शन्नो मित्रसंवरुणः शन्नो भवत्वर्जमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमः नमो ब्रह्मणे नमस्ते वाय त्वामेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि हृदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्ययत्राः स्थिरैरङ्गैः सुष्ठुवागंसस्त्वनुभिः व्याशेम देवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः हरिः ॐ ॐ नमो ब्रह्मणे नमो अश्वग्नये नमो पृथिव्यै नमो ओषधिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्ति शान्ति शान्तिः हरिः ॐ यश्चन्द्रशा मृषभो विश्वरूपः छन्दोभ्योऽध्वमृता आशम्भूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारण भूयाशं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यं भूरिविश्रुवं ब्रह्मणकोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः हरिः ॐ तच्छयोरावृणीमहे गातियज्ञाय गातियज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्णो सन्तोषदिः मधुनक्तो मुतोषसि मधुमत्पाठ्यवगुं रजः मधुद्दौरस्तु न पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माद्भिर्गावो भवन्तु नः ॐ शान्ति शान्ति शान्तिः हरिः ॐ वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्मयेधि वेदस्य मानेस्तः श्रुतं मे मा पुरः आसीत्।
अनेनाधीते एव रात्रं संदधामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् अवतु वक्तारम् ओम शांति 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 हरि ओम पूर्णम।